मानवाः सुरक्षसो विश्वे नो देवाः अवसागमान्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः गुंसस्तनो विरसेमहि देवहितं यदायुः शतमिन्द्र शरदो अन्ति देव यत्रा नक्षत्रा चरसन्तनूनां पुत्रासो यत पितरो भवन्ति मानु मध्यारिरितायुग्रवन्तो अदितिरोरदिति अन्तरिक्षमदिति माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजनाः अदितिजानमदिति जनित्वां द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुं शान्तिरेव शान्ति सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्ति भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणिगृभ्या नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वे देव्यो नमः। सर्वे ब्राह्मणेभ्यो नमः। सिद्धिबुद्धि सहिताय श्रीमन्महागणाधिपतये नमः। ब्रह्म पुराण स्तोत्रः। देव नारायणाय नमो नमः।